नमः सोमाय च रुद्राय च नमः साम्राय च वरुणाय च नमः चन्द्राय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्ते दहनीयते च नमो वृक्षेभ्यो हरिकेशेभ्यो नमः पाराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवपराय च